नववादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। प्रधानमंत्री नरेंद्र मोदी अद्य ग्रेटर नोएडा स्थले ऐषमः सेमिकॉन इंडिया इति सम्मेलनस्य कुर्यात् शुभारम्भम्। त्रिदिनात्मके अत्र सम्मेलने भारतं सेमीकंडक्टर इति क्षेत्रस्य वैश्विकं केन्द्रं भवेत् इति विषये समाचरेत् चर्चा। ग्रीन हाउस हाइड्रोजन इति विषये द्वितीयान्ताराष्ट्रिय सम्मेलनस्य आयोजनम् अद्य प्रभृति। नवदिल्ली स्थिते भारतमण्डपम् इत्यत्र आयोज्यमानं सम्मेलनं दृश्यश्रव्यतन्त्रमाध्यमेन सम्बोधयेत् प्रधानमन्त्री नरेंद्र मोदी। हरियाणा विधानसभा निर्वाचनाय सकलदल प्रत्याशिनां नामाङ्कनं प्रवर्तमानम्। अनिल विज इत्येतं समेत्य भाजपेति दलस्य 25 नेतारः अद्य कुर्युः नामाङ्कनम्। तावत् आप इति दलेन 11 प्रत्याशी समन्विता, एका इतोपि सूचिः प्रकाशिता। दिल्ली मदिरा नीतिगत भ्रष्टाचार प्रकरणे अरविंद केजरीवालं समेत्य 6 आरोपिणां राउस एवेन्यू कोर्ट इति न्यायालये उपस्थितिः। सीबीआई इति अभिकरणस्य चतुर्थपत्रानुसारं न्यायालयेन आरोपिणः परिपृष्टाः आसन्। क्रीडावार्तायाम् एशियन चैंपियंस ट्रॉफी हॉकी इति प्रतियोगितायां भारतस्य सामुख्यं मलेशिया दलेन समम् अद्य। प्रतियोगितायां तृतीयवारं जयमनसा खेलिष्यति भारतम्। एताः आसन् प्रवाहि वार्ताः। साम्प्रतं विस्तरेण वार्ताः। प्रधानमंत्री नरेंद्र मोदी अद्य ग्रेटर नोएडा इति स्थले ऐषमः सेमिकॉन इंडिया इत्येतस्य उद्घाटनं कुर्यात्। त्रिदिनात्मकस्य एतस्य कार्यक्रमस्य विषयः अस्ति शेपिंग द सेमीकंडक्टर फ्यूचर इति। एतस्मिन् सम्मेलने भारतस्य सेमीकंडक्टर इति पदार्थ संबद्ध रणनीतेः अथ नीतेः अपि प्रदर्शनं भवेत्, यद्धि भारतं सेमीकंडक्टर इति क्षेत्राय वैश्विक केन्द्रत्वेन विकसितं स्यात् इति चिन्तने आधारितम् अस्ति। एतस्मिन् सम्मेलने विश्वस्य शीर्ष नेतृत्वानां सहभागिता भविष्यति। सममेव अत्र 250 प्रदर्शकाः अथ 150 वक्तारः सहभागितां समाचरिष्यन्ति। ग्रीन हाइड्रोजन इत्येतस्मिन् विषये द्वितीयस्य अन्ताराष्ट्रिय सम्मेलनस्य आयोजनम् अद्य प्रभृति नवदिल्ली स्थिते भारतमण्डपम् इत्यत्र भवेत्। प्रधानमंत्री नरेंद्र मोदी एतत् सम्मेलनं वीडियो कॉन्फ्रेंस इति दृश्य श्रव्य तन्त्रमाध्यमेन सम्बोधयेत्। एतस्य आयोजनस्य उद्देश्यं ग्रीन हाइड्रोजन इत्यभियानस्य संवर्धनम् अस्ति। एतदर्थं च प्रशासनेन प्रायः 90,सहस्र कोट्यधिकरूप्यकात्मकः राशिः उद्घोषितः अस्ति। अत्रावसरे आयोजितायां प्रदर्शिन्यां ग्रीन हाइड्रोजन इत्येतत् सम्बद्धानाम् उत्पादानाम् अथ प्रविधिसम्बद्धानां 20,100 निदर्शनानि भवेयुः। 150 राष्ट्रियाः अन्ताराष्ट्रियाः च वक्तारः अत्र सम्मिलिताः भवेयुः। एतस्य हि सम्मेलनस्य आयोजनं नवीकरणीयोर्जा मन्त्रालयः भारत प्रशासनस्य प्रधान वैज्ञानिक कार्यालयस्य सहयोगेन करोति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य चिकित्साकर्मिभ्यः राष्ट्रिय फ्लोरेंस नाइटिंगेल पुरस्कारान् प्रदद्यात्। 73,990 वर्षे समारब्धः एषः राष्ट्रिय फ्लोरेंस नाइटिंगेल इति पुरस्कारः स्वास्थ्य परिवार कल्याण मन्त्रालयद्वारा चिकित्सकसहयोगिभ्यः तत्क्षेत्रीयेभ्यः च समाजाय तदीयसेवाभ्यः उत्कृष्टकार्येभ्यः च प्रदास्यते। विदेशमन्त्री डॉक्टर एस जयशंकरः द्विदिनात्मिकीं यात्राम् उद्दिश्य जर्मनी देशं गतः अस्ति। तत्र बर्लिन् नगरे डॉक्टर जयशंकरः जर्मनी देशस्य विदेशमन्त्रिणा अथ अन्यैः प्रमुखनेतृभिः समं मन्त्रणां समाचरेत्। एतेषां सम्मेलनानाम् उद्देश्यं द्विपक्षीयसम्बन्धानां समीक्षणम् अथ सहयोगस्य नवावसराणाम् अन्वेषणम् अस्ति। तावत् यात्रायाः प्रथमे दिने विदेशमन्त्री भारत जर्मनी देशयोः मध्ये इतोपि रक्षा सहयोग समेधने चर्चां कृतवान् आसीत्।
सममेव तेन जर्मनी देशतः निर्यातनियन्त्रणसम्बद्धं कथञ्चित् शैथिल्यं प्रदातुं निवेदितः आसीत्। हरियाणा विधानसभा निर्वाचनाय सर्वेषां दलानां प्रत्याशिनः स्वीयं नामाङ्कनं कुर्वन्तः सन्ति। हरियाणा राज्यस्य 90 विधानसभासनेभ्यः नामाङ्कनाय अन्तिमदिनाङ्कः श्वः भविष्यति। एतदर्थं सर्वदलानां प्रत्याशिनः यथाशीघ्रं नामाङ्कनं कुर्वन्ति। भारतीय जनता पार्टी इति दलस्य नेता अथ राज्यस्य पूर्वगृहमन्त्री अनिल विज इत्यसौ अम्बाला छावनी इत्यासनात् स्वीयं नामाङ्कनं कुर्यात्। तत्रैव कंवरपाल गुर्जर इत्यसौ जगाधरी विधानसभासनाय स्वनामाङ्कनं समर्पयेत्। तत्रैव जेपी दलाल इत्यसौ लोहारूतः, ज्ञानचन्द्रगुप्ता पंचकूला विधानसभातः अथ च ओम प्रकाश धनखडः बादलीतः नामाङ्कनं कुर्युः। भाजपादलीयाः 25 नेतारः अद्य स्वीयं नामाङ्कनं कुर्युः। नामाङ्कनावधौ भाजपादलीयाः वरिष्ठनेतारः उपस्थिताः भवेयुः। हरियाणा राज्यस्य मुख्यमंत्री नायब सिंह सैनी इत्येषः लाडवा विधानसभा क्षेत्राय भाजपा प्रत्याशित्वेन स्वीयं नामाङ्कनम् अकरोत्। केन्द्रीय मन्त्री अथ हरियाणा राज्यस्य पूर्व मुख्यमंत्री मनोहर लाल खट्टरः अपि अत्रावसरे उपस्थितः आसीत्। नामाङ्कनात् पूर्वं नायब सिंह सैनी इत्येषः मार्गप्रचारयात्राम् अकरोत् अथ असौ प्रचण्डविजयावाप्तौ स्वकं दृढं विश्वासं प्रकटितवान्। हरियाणा राज्ये आयोजयिष्यमाणाय विधानसभा निर्वाचनाय आम आदमी पार्टीति दलेन अपि स्वीया 11 प्रत्याशि समन्विता तृतीया सूचिः प्रकाशिता। तृतीय सूच्यनुगुणम् आम आदमी पार्टीति दलेन साम्प्रतं यावत् आहत्य 40 प्रत्याशिनां नामानि तत्र घोषितानि सन्ति। इतः पूर्वमपि दलेन 9 प्रत्याशि समन्विता स्वीया द्वितीया सूचिः प्रकाशिता आसीत्। दिल्ली मदिरा नीतिगत भ्रष्टाचार प्रकरणे अरविंद केजरीवालं समेत्य 6 आरोपिणाम् अद्य राउस एवेन्यू कोर्ट इति न्यायालये उपस्थितिः भवेत्। तत्र सीबीआई इति अभिकरणस्य 4th पत्रानुसारं न्यायालयेन ते 6 आरोपिणः परिपृष्टाः आसन्। केन्द्रीय गृहमंत्री अमित शाहः दिल्ल्यां भारतीय साइबरापराध समन्वय केन्द्रस्य प्रथमे स्थापना दिवस समारोहे सहभागम् अकरोत्। साइबरापराधस्य अवरोधाय असौ प्रमुख प्रकल्पान् अपि तत्र समुद्घाटयत्। अत्रावसरे असौ उक्तवान् यत् I4C इति समन्वय केन्द्रस्य यदा स्थापना कृता आसीत् तदा केवलम् एकेन विचाराधारेण कृता आसीत्। अधुना यदा सिंहावलोकनं कुर्मः तदा पश्यामः यत् 15-200 ऐषमः अर्थात् 24-200 एषा विचारयात्रा प्रकल्पत्वेन परिवर्तिता अभवत्। अमितशाह उक्तवान् यत् प्रविधिः एकतः यदि वरदानरूपः सिद्धः तर्हि अपरतः संकटाः अपि वर्धिताः सन्ति। भारतीय साइबरापराध समन्वय केन्द्र प्रभृति प्रकल्पाः राष्ट्रसुरक्षायां महत् योगदानं कुर्युः इति। साइबर सुरक्षा के बगैर देश का विकास इस समय में असंभव है। साइबर सुरक्षा राष्ट्रीय सुरक्षा का एक अहम पहलू बन गया है, जिसके बगैर हमारी राष्ट्र की सुरक्षा भी करना असंभव है। सवीर्यम करवावहे का ये जो उपनिषदों का मंत्र है, वो मंत्र एक साथ काम करने के लिए, एक साथ समान उद्देश्य के काम करने के लिए, एक रास्ते पर चलने के लिए और एक साथ सफलता प्राप्त करने के लिए प्रयत्नशील रहने के लिए, इससे बड़ा कोई वाक्य हो नहीं सकता। 4 प्रमुख साइबर प्लेटफॉर्म का शुभारंभ किया गया है। साइबर फ्रॉड मिटिगेशन सेंटर मोदी जी की एक परिकल्पना थी। साइबर कमांडो का शुभारंभ, समन्वय प्लेटफॉर्म का शुभारंभ और सस्पेक्ट रजिस्ट्री इसका शुभारंभ। 10 सितंबर से I4C देश
व्यापी एक जन जागरूकता अभियान भी आरंभ कर रहा है। केंद्रीय वाणिज्योद्योग मंत्री पीयूष गोयलः अथ च अबुधाबी इत्यस्य क्राउन प्रिंस पदासीनः शेख खालिद बिन जायद अल नाह्यान इत्यसौ मुम्बई महानगरे आयोजिते भारत संयुक्तारबामीरात व्यापारोपवेशने सम्मिलितौ अभवताम्। उपवेशनं सम्बोधयन् केंद्रीय मंत्री पीयूष गोयलः उक्तवान् यत् क्राउन प्रिंस इत्येतस्य एतया यात्रया देशयोः मिथः सम्बन्धाः इतोपि दृढाः भवेयुः। विगतेषु कतिपयवर्षेषु क्राउन प्रिंस इत्यस्य नेतृत्वे संयुक्तारबामीराते सकारात्मकानि परिवर्तनानि जातानि। अतः अस्माकं विश्वासः अस्ति यत् मुम्बई महानगरे आरब्धा एषा सहभागिता अपि देशाभ्यां परिवर्तनकारिणी सेत्स्यति। गणेशोत्सवस्य पावनावसरे समारब्धः एषः प्रकल्पः भविष्यस्य नूतनम् अध्यायं रचयेत् इति। Mr. Modi had said, we regard the UAE as an important partner. The local currency settlement, which first started between UAE and India, it can be a game changer in terms of bringing down our cost of trade and take the relationship and our trade to greater heights. The Jafsa Dubai is now going to host the Bharat Mart. The SIPA is truly going to start a new chapter in expanding our trade. चीन देशे अनुवर्तमानायाम् एशियन चैंपियंस ट्रॉफी हॉकी इति प्रतियोगितायाम् अद्य भारतस्य साम्मुख्यं मलेशिया दलेन समं भवेत्। एतस्यां प्रतियोगितायां भारतेन साम्प्रतं यावत् खेलिते स्पर्धाद्वये जयः प्राप्तः। प्रतियोगितायाः प्रथमे द्वन्द्वे भारतेन चीन दलं 0 विरुध्य अङ्कत्रयस्य अङ्कान्तरालेन पराभूय स्वीयं खेलाभियानं समारब्धम् आसीत्। ततः अनन्तरं द्वितीये द्वन्द्वे भारतेन जापान दलं 1 विरुध्य 5 अङ्कान्तरालेन पराभूय सफलता प्राप्ता आसीत्। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्। कश्मीर से कन्याकुमारी तक